ॐ श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः। अथ शुक्रचतुर्विंशतिनामस्तोत्रम्। शृण्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभम्। रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम्। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजो निधिर्ज्ञानदाता योगी योगविदां वरः। दैत्यसञ्जीवनो धीरो दैत्यनेतोशनाकविः। नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः। अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। चतुर्विंशतिनामानि अष्टोत्तरशतं यथा। देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। यैदं पठति स्तोत्रं भार्गवस्य महात्मनः। विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन्। प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान्। राज्यं समस्तधनधान्ययुतां समृद्धिम्। इति श्रीस्कन्दपुराणे श्रीशुक्रचतुर्विंशतिनामस्तोत्रं सम्पूर्णम्। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः। वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः। परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यं स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ ध्यानम्। मृणालकुन्देन्दुषयोजशुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थनिधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानु जाढ्यहरः पातु जङ्घे ज्ञानवतां वरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। यैदं कवचं दिव्यं पठन्ति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। कुर्वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभम्। रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम्। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत्। तेजो निधिर्ज्ञानदाता योगी योगविदां वरः। दैत्यसञ्जीवनो धीरो दैत्यनेतोषना कविः। नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः। अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। यैदं पठति स्तोत्रं भार्गवस्य महात्मनः विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन् प्राप्नोति नित्यमतुलां श्रियमीक्षितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिम्। इति श्रीस्कन्दपुराणे श्रीशुक्रचतुर्विंशतिनामस्तोत्रं सम्पूर्णम्। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यं स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ ध्यानम्। मृणालकुन्देन्दुषयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थनिधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनयुतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः जिह्वा मे चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानु जाढ्यहरः पातु जङ्घे ज्ञानवतां वरः गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। यैदं कवचं दिव्यं पठन्ति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभम् रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम्। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात् तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजोनिधिर्ज्ञानदाता योगी योगविदां वरः। दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। यैदं पठति स्तोत्रं भार्गवस्य महात्मनः विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन् प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिम्। इति श्रीस्कन्दपुराणे श्रीशुक्रचतुर्विंशतिनामस्तोत्रं सम्पूर्णम्। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यं स्त्रीकामः श्रियमुत्तमां। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ ध्यानम्। मृणालकुन्देन्दुषयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थनिधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु। कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानु जाढ्यहरः पातु जङ्घे ज्ञानवतां वरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। यैदं कवचं दिव्यं पठन्ति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभम्। रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम्। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत्। तेजो निधिर्ज्ञानदाता योगी योगविदां वरः। दैत्यसञ्जीवनो धीरो दैत्यनेतोषनाकविः। नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः। अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। चतुर्विंशतिनामानि अष्टोत्तरशतं यथा। देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। यैदं पठति स्तोत्रं भार्गवस्य महात्मनः। विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन्। प्राप्नोति नित्यमतुलां श्रियमीप्सितार्थान्। राज्यं समस्तधनधान्ययुतां समृद्धिम्। इति श्रीस्कन्दपुराणे श्रीशुक्रचतुर्विंशतिनामस्तोत्रं सम्पूर्णम्। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः। वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः। परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभाषा भषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्। विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यं स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ ध्यानम्। मृणालकुन्देन्दुषयोजसुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थनिधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानु जाढ्यहरः पातु जङ्घे ज्ञानवतां वरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। यैदं कवचं दिव्यं पठन्ति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। वन्तु मुनयः सर्वे शुक्रस्तोत्रमिदं शुभम्। रहस्यं सर्वभूतानां शुक्रप्रीतिकरं शुभम्। येषां सङ्कीर्तनान्नित्यं सर्वान् कामान् वाप्नुयात्। तानि शुक्रस्य नामानि कथयामि शुभानि च। शुक्रः शुभग्रहः श्रीमान् वर्षकृद्वर्षविघ्नकृत् तेजो निधिर्ज्ञानदाता योगी योगविदां वरः। दैत्यसञ्जीवनो धीरो दैत्यनेतोशनाकविः नीतिकर्ता ग्रहाधीशो विश्वात्मा लोकपूजितः। शुक्लमाल्याम्बरधरः श्रीचन्दनसमप्रभः अक्षमालाधरः काव्यः तपोमूर्तिर्धनप्रदः। चतुर्विंशतिनामानि अष्टोत्तरशतं यथा देवस्याग्रे विशेषेण पूजां कृत्वा विधानतः। य इदं पठति स्तोत्रं भार्गवस्य महात्मनः विषमस्थोऽपि भगवान् तुष्टः स्यान्नात्र संशयः। स्तोत्रं भगोरिदमनन्तगुणप्रदं यो भक्त्या पठेच्च मनुजो नियतः शुचिः सन् प्राप्नोति नित्यमतुलां श्रियमीक्षितार्थान् राज्यं समस्तधनधान्ययुतां समृद्धिम्। इति श्रीस्कन्दपुराणे श्रीशुक्रचतुर्विंशतिनामस्तोत्रं सम्पूर्णम्। अथ शुक्रकवचम्। नमस्ते भार्गवश्रेष्ठ देवदानवपूजितः वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारगः परेण तपसा शुद्धः शङ्करो लोकशङ्करः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभाषाभषिताम्बरः। यस्योदये जगत्सर्वं मङ्गलाहं भवेदिह। अस्तं याते यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवः तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गीर्वाणवन्दितं। जीवपुत्राय यो विद्यां प्रादास्तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितं फलम्। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेत् राज्यं स्त्रीकामः श्रियमुत्तमां। भृगुवारे पठेत्येन पाठितव्यं समाहिते। अन्यवारे तु होरायां पूजयेद् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः। अथ ध्यानम्। मृणालकुन्देन्दुषयोजशुप्रभं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थनिधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोते मे चन्दनयुतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। जिह्वा मे चोषणः पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानु जाढ्यहरः पातु जङ्घे ज्ञानवतां वरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। यैदं कवचं दिव्यं पठन्ति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः।